बच्चों, आज हम कक्षा 7 संस्कृत एड ग्रेड अभ्यास पुस्तिका का 8वां पाठ गुरु गोविंद सिंह के प्रश्न उत्तर लिखेंगे। निर्देशः बहुविकल्पीय प्रश्नः। प्रश्न 1, चंडी चरितम इति रचना अस्ति, तो इसका उत्तर है स गुरु गोविंद सिंहस्य। प्रश्न 2, खालसा दीक्षायाः बाह्य चिन्हानि सन्ति, तो इसका उत्तर है स पंच। प्रश्न 3, एकमेव भगवतः ज्योति अस्मिन् वाक्ये अव्यय पदम अस्ति, तो इसका उत्तर है ब एव। प्रश्न 4, सिक्खा आत्मरक्षणाय धारयन्ति, तो स खड्गम। प्रश्न 5, विचित्र नाटकान इति रचना अस्ति, तो इसका उत्तर है अ गुरु गोविंद सिंहस्य। निर्देशः रिक्त स्थानानि पूरयत। प्रश्न 6, गुरु गोविंद सिंह सिख धर्मस्य प्रवर्तकः। प्रश्न 7, सिख धर्मस्य अंतिम गुरु गोविंद सिंह आसीत्। प्रश्न 8, धरन्तु इति पदे बहुवचनम् अस्ति। प्रश्न 9, यस्य हृदये पुण्यज्योतिषः प्रकाशो अस्ति स एव खालसा भवति। प्रश्न 10, गुरु गोविंद सिंह स्ववीरगाथां विचित्र नाटकम् इति पुस्तके सूचितवान्। निर्देशः एक पदेन उत्तरं लिखत। प्रश्न 11, गुरु गोविंद सिंहस्य जन्म कस्मिन् नगरे अभवत्, तो पटना नगरे। प्रश्न 12, सिख धर्मानुयायी के, तो सिक्खा। प्रश्न 13, गुरु गोविंद सिंह कस्य धर्मस्य दशमः गुरु, तो सिक्खा नाम। प्रश्न 14, गुरु गोविंद सिंहस्य काव्यं किम, तो चंडी चरितम। निर्देशः एक वाक्येन उत्तरं लिखत। प्रश्न 15, के भक्ताः आसन्, तो कबीरः गुरु नानकः सूरदासा द्वयः भक्ता आसन्। प्रश्न 16, गुरु गोविंद सिंह अबाल्यात् किं कृतवान्, तो सः अबाल्यात् जनानां शक्तिं जागरितुम् आत्मविश्वासेन कार्यं कृतवान्। प्रश्न 17, तस्मिन् समये कस्य मुगल शासकस्य शासनमासीत्, तो तस्मिन् समये भारतीय संस्कृते विनाशकस्य क्रूरस्य मुगल शासकस्य औरंगजेबस्य शासनमासीत्। प्रश्न 18, वीर रस्य सहज कवि कः आसीत्, तो गुरु गोविंद सिंह वीर रसे सहज कवि आसीत्। निर्देशः दीर्घ उत्तरं लिखत। प्रश्न 19, पाठे आक्तानां धर्म संरक्षकाणां वीर पुरुषाणां विषये एकम एकम वाक्यं लिखत, तो विवेकानंद उत्तिष्ठः जाग्रत प्राप्य वरानि बोधत। विवेकानंदस्य ध्येयवाक्यम् अस्ति शिवाजी। शिवाजी बाल्यकालात् अतिवीरः साहसी च आसीत्। महाराणा प्रतापः मेवाड़ राज्यस्य महान योद्धा आसीत्। प्रश्न 20, विभिन्न धर्मेषु पूजा स्थलान् किं किं कथ्यते सूची निर्माणं कुरुत। यथा बौद्ध धर्मे चैत्यालयः, हिंदू धर्मे मंदिरः, इस्लाम धर्मे मस्जिदः, जैन धर्मे देरासरः, पारसी धर्मे अग्निमंदिरः, ईसाई धर्मे गिरजाघरः, सिख धर्मे गुरुद्वाराः। प्रश्न 21, उचितम अव्ययपदं चित्वा कथां पूरयत। सत्वरं पुरा इति अंधः मंद मंद बहि एकदा शीघ्रं उच्चे अपरि शनै शनै परितः पुरतः, तो पुरा काले एकस्मिन् वने बहवः पशु पक्षिणः निवसन्ति स्म। एकदा वनस्य अन्तः नूतन वर्षस्य सभा आसीत्। शशकः कच्छपं सत्वरम् आगच्छतु इति उक्त्वा शीघ्रं सभां गतवान्। स्थूलः गजः मन्दं मन्दम् आगतः। मुष्कः बिलात् बहिः आगत्य सभां गतः। सर्वे पशुपक्षिणः आगत्य
मंचस्य पारितः उपविष्टः सभास्थलं पुरतः वानराः आसन्। सिंहे उच्चे गर्जनं कृत्वा मंचस्य उपरि उपविष्टः सिंहं भाषणं दत्त्वा शुभकामनां दत्तवान्। सर्वे मिष्टान्नं खादितवन्तः। कच्छपः शनैः शनैः विलम्बेन आगतान् तं दृष्ट्वा सर्वे हसितवन्तः। प्रश्न 22 सिख धर्मस्य परिचयः लिखत। गुरु नानकः एव सिख धर्मस्य प्रवर्तकः। सः एव तेषां प्रथम गुरुः आसीत्। गुरु गोविंद सिंह तु दशमः अन्तिमश्च गुरु आसीत्। गुरु ग्रंथ साहिब सिखानां धर्म ग्रंथम् अस्ति। सिखानां पूजा स्थलान् गुरुद्वारा साहिब कथ्यते। ननकाना साहिब सिखानां प्रसिद्धं तीर्थस्थलं वर्तते यत् गुरु नानक देवस्य जन्मस्थानम् अस्ति। वर्तमानस्य पाकिस्तान देशे अयं स्थलः अस्ति। वाहे गुरु जी का खालसा, वाहे गुरु जी की फतह। खालसा ईश्वरीय भवति, ईश्वरस्य विजयः निश्चयति। सिखानां प्रमुखम उद्घोषम् अस्ति। एक ओंकार सिख धर्मस्य मूल मंत्रम अस्ति। इसी के साथ हमारा यह अध्याय यहीं समाप्त होता है। जल्दी ही हम अगले अध्याय के साथ पुनः मिलेंगे।